श्रीमते रामानुजाय नमः। अजाक्षेमा षोडशीस्तोत्रम् यश्चक्रे रङ्गिणा स्तोत्रं क्षेमा षोडशी नामकं वेदव्यासस्य तनयं वेदाचार्यमश्रयेत्। श्रीराङ्गे सयया करोचि जगतां श्रेष्ठे प्रतिष्ठाक्षया नामोऽत्र च भोग नात्रामोऽत्र च भोगमक्षय सुखं मोक्षं च दत्तत्रिषम तत्स्वातन्त्र्यमपश्य कल्पितजगत्क्षेमातिहृदा स्वता शान्तिस्ते करुणा सखी विजयतां क्षेमाय सर्वात्मनं पापानां प्रथमोऽस्म्यहं भवति चेत् शास्त्रप्रमाणं परम श्रीराङ्गे स न विद्यतेऽत्र विषया सन्तेव तेषाक्षिणं पृष्ट्वा तानधुना मयोदितमिदं सत्येन गृह्येत चेद् सत्यायुक्तमिति क्षमस्व भगवान् सर्वं तदस्मात् कृतं त्वक्क्षान्ति खलरङ्गराजमहति तस्याः पुनस्तोषणे परया तं न समस्तचेतनकृतं पापं ततो मामकं लक्ष्यम् अन्येति न मोक्तुमर्हसि यथा कुत्रापि तुल्यो मया नान्यसीदति पापकृत्तदधुना लब्धं तु नोपेक्ष्यत पुण्यं पापमिति द्वयं खलु तयो पूर्वेण यत्साध्यते यत्त्वात् विस्मृतिकारकं तनुवृतां रङ्गे सञ्जायते पश्चात्यस्य तु यत् फलं तदयिते दुःखक्षदशनारकं तेन अनेन कृतं तदेव शिशुनेत्यस्मत्कृतं क्षम्यतां पुण्यं यत्तव पूजनं भवति चेत् तत्कर्तुरिष्टे कृते तस्याद्रङ्गपते कृता प्रतिकृतं सर्वेऽपि तत् कुर्वते पापं चेदपराधये भवतात् तत्कर्ते संरक्षणे शान्तिस्ते निरुपाधिका निरुपमा लक्ष्ये तत्क्षम्यतं न देहे त्राणि कृतान्यनेन निरयैर्नालं पुनः कल्पितै पापानामिति मत्कृते तदधिकान् कर्तुं प्रवृद्धे त्वयि तेभ्योऽप्यधिकानि तान्यहमपि क्षुद्रा करोमि क्षण तद्यन्यस्तव निष्फला खलु भवेत् तत्ते क्षमैव क्षमा सम्भूयाखिलपातकैर्बहुविधां स्वं फलं दीयतां सर्वं शय्यमिदं मया त्वयि हरे जाग्रत्यभित्रातरि दुःखाक्रान्तमवेक्ष्यमामिह जनो दुष्टाशयास्तदगुणं शान्त्या दिनप्रति दुर्वचं यदि वदेदं सोढुं न तच्छक्यते शान्तेर्नामवरो गुणस्तव महां श्रीरङ्गपृथ्वी पते सोऽयं षण्णपि शापराधनिवः भावेन विद्योतते तस्मान्नेकविधपराधकरणे निष्ठावतानित्यस प्राप्नोत्येषमय प्रकाशमतुलां प्राप्स्याम्यहं च प्रथम मतपापक्षपणाय योजयसि चेदं घोरेरदण्डेन मम रङ्गाधीश्वर केवलाकरणात् दुःखं मम स्यान्महत् तद्राष्टरभवतोऽपि दुःखमतुलां घोरं दयालो भवेत् तस्मात्तेऽपि सुखाय मत्कृतमिदं सर्वं त्वया क्षम्यतां देव त्वं शरणं प्रपन्नमपि मां दुःखान्यनान्याश्रयं बाधान्ते यदि सर्वपापनिवहात्
त्वमोक्षयिष्याम्यहम् इत्योक्तं तव वाक्यमर्थविदुरं जायेत यदवा भवान् तत्र असक्त इति प्रतेत ततो मां रक्षतु त्वक्षमं न त्वां क्षाम्यसि चेदिदं मम कृतं नान्यस्त्रकादेक्षति पूर्वं यदसमभूत तदेव हि पुनर्जायेत तज्जायताम् यदवा स्यादधिकांशसोऽपि शुभान् दावोस्तमेतादृश स्वामीन् दाशजनस्तवायमधिकं स्वैरेण दूरी भवेत् सोऽहं शूद्रतया जुगोप्सिततमं दुष्कर्म नित्यं स्मरण कुर्वं काममसोद्धरीतिरभवं श्रीरङ्गपृथिवीपते एतत्ते महतो विशुद्धमनसा स्मर्तुं न युक्तं खलु शान्त्या विस्मरतत्ततोऽहमसुखन् मुक्तो भवेयं सुखी तत्तत्कर्मफलानुरूपमखिलो लोकस्त्वया सृज्यते तस्मात् कर्मवसम्पदत्वधिकं भक्तिं तवापेक्ष्य मम श्रीराङ्गेश्वर तत्प्रशान्ति विधये शान्त्या निराकृत्य मे सर्वपातकुमा सुदर्शय वा स्वातन्त्र्यमज्ज्वलम् श्रीराङ्गेश वचो मदीय मधुना व्यक्तं तया श्रूयतां पुण्यं तत्फलशङ्कमात्र विहरात् भूयं न मां प्राप्नुयात् पापं नैव तथा फलं वितनुते शक्यं न तदवारणं तत्शान्त्या तव शक्यमेव तदिहं साध्यस्त्वया कल्पितां श्रीराङ्गेश्वर पुण्यपापफलयो स्वाधीनतां कुर्वतो सर्वे सुखदुःखयो स्वयमहं मग्नाशयो मामपि स्मर्तुं न प्रोवाम किं पुनरहं त्वामन्तरन्तः स्थितं तत्ते त्वं च मया निरास्य कुरु मे त्वज्ञानयोग्यं दशम् अल्पं चेदणवक्षणीय शरण दारोप्यतामातकृतं किञ्चेद् भूरि भवेदिदां यदि गुरुन् सम्प्रेक्ष्य मे तेज्यतं यदवा अनन्तमनन्तवैव वजुषो रङ्गाक्षमा वल्लभ तक्षान्त्या खलु लक्ष्यतामनुगुणा मानीयतां त्वद्दया सन्त्यक्त सर्वविहिता क्रियमर्थकाम श्रद्धालुमन्वहमनुष्ठितनित्यकृत्यम् अत्यन्तनास्तिकमनात्मगुणोपपन्नं मां रङ्गराजपरया कृपया क्षमस्व श्रीमान् कोडण्णवाये कलशजलनिधौ कौस्तुभं स्ववतीर्ण श्रीवेदव्यासभट्टा रकत्ननयवरो रङ्गराजस्यैर्जं वेदाचार्याग्रनाम्ना विदितगुणगणो रङ्गिणस्तोत्रमेतद् चक्रे नित्यविजाप्यं सकलतनुवृतं सर्वपापापनुत्यै यश्चक्रे रङ्गिणस्तोत्रं क्षमा षोडशीनामकं वेदव्यासस्य तनयं वेदाचार्यतमाश्रये श्रीमते नारायणाय नमः।